नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। आं संसृष्टं समाकृतस्तुभ्यं दत्तां वरुणसमन्यो ह्रीं दधानाहुतेश्वरपराविदासो आपनिरयन्तां क्रोमं स्वभावं भुभावं भुवं स्वाहा। आं संसृष्टं भुवं भुभावं स्वभावं मां संसृष्टं धनोभयं समाकृतस्तुभ्यं दत्तां वरुणसमन्यो ह्रीं दधानाहुतेश्वरपराविदासो प्रणीतां क्रों ॐ नमो हिरण्यबाहवे सेनान्यदिशान्तिपदे नमो नमो वृक्षेभ्यो नमो नमः कृष्णवेदाय धावते सन्तनापदे नमः। आं संसृष्टं धनोभयं समन्यो ह्रीं संसृष्टं धनोभयं समाकृतस्तुभ्यं दत्तां वरुणसमन्यो ह्रीं दधानाहुतेश्वरपराविदासो प्रणीतां क्रों नमः भुवं स्वाहा। ओं भुवं भुवं स्वभावं मां संसृष्टं धनोभयं समाकृतं नमो नमो व्रातेभ्यो राजपतिभ्यो नमो नमो गणेभ्यो गणपतिभ्यो नमो नमो विरूपेभ्यो।